सुब्रह्मण्यं प्रणम्यहं सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा, द्वितीयो स्कन्द एव च, अग्निभूश्च तृतीयः स्यात्, बाहुळेयश्च चतुर्थकः। गाङ्गेयः पञ्चमो विद्यात्, षष्ठः श्रवणोद्भवः, सप्तमः कार्तिकेयः स्यात्, कुमारः स्यादधाष्टकः। नवमः षण्मुखश्चैव, दशमः कुक्कुटध्वजः, एकादशः शक्तिधरो, गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी, षाण्मातुरचतुर्दशः, क्रौञ्चभित् पञ्चदशकः, षोडशः शिखिवाहनः। एतत् षोडशनामानि जपेत् सम्यक् सदादरम्। विवाहे दुर्गमे मार्गे, दुर्जये च तथैव च। कवित्वे च महाशस्त्रे, विज्ञानार्थी फलं लभेत्। कन्यार्थी लभतेत् कन्या, जयार्थी लभते जयम्। पुत्रार्थी पुत्रलाभश्च, धनार्थी लभते धनम्। आयुरारोग्यवस्यश्च, धनधान्यसुखावहम्। सुब्रह्मण्यं प्रणम्यहं सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा, द्वितीयो स्कन्द एव च, अग्निभूश्च तृतीयः स्यात्, बाहुळेयश्च चतुर्थकः। गाङ्गेयः पञ्चमो विद्यात्, षष्ठः श्रवणोद्भवः, सप्तमः कार्तिकेयः स्यात्, कुमारः स्यादधाष्टकः। नवमः षण्मुखश्चैव, दशमः कुक्कुटध्वजः, एकादशः शक्तिधरो, गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी, षाण्मातुरचतुर्दशः, क्रौञ्चभित् पञ्चदशकः, षोडशः शिखिवाहनः। एतत् षोडशनामानि जपेत् सम्यक् सदादरम्। विवाहे दुर्गमे मार्गे, दुर्जये च तथैव च। कवित्वे च महाशस्त्रे, विज्ञानार्थी फलं लभेत्। कन्यार्थी लभतेत् कन्या, जयार्थी लभते जयम्। पुत्रार्थी पुत्रलाभश्च, धनार्थी लभते धनम्। आयुरारोग्यवस्यश्च, धनधान्यसुखावहम्। सुब्रह्मण्यं प्रणम्यहं सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा, द्वितीयो स्कन्द एव च, अग्निभूश्च तृतीयः स्यात्, बाहुळेयश्च चतुर्थकः। गाङ्गेयः पञ्चमो विद्यात्, षष्ठः श्रवणोद्भवः, सप्तमः कार्तिकेयः स्यात्, कुमारः स्यादधाष्टकः।
नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरं विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम् सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयः स्यात् बाहुळेयश्चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारः स्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरं विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम् सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयः स्यात् बाहुळेयश्चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारः स्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरं विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम्
पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम् सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयः स्यात् बाहुळेयश्च चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारः स्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम् सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयः स्यात् बाहुळेयश्च चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारः स्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम् सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा
द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयः स्यात् बाहुळेयश्चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारः स्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम् सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयः स्यात् बाहुळेयश्चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारः स्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम् सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयः स्यात् बाहुळेयश्चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारः स्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि
जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम् सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयः स्यात् बाहुळेयश्च चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारः स्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम् सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयः स्यात् बाहुळेयश्च चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारः स्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम्
सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा, द्वितीयो स्कन्द एव च, अग्निभूश्च तृतीयः स्यात्, बाहुळेयश्चतुर्थकः। गाङ्गेयः पञ्चमो विद्यात्, षष्ठः शरवणोद्भवः, सप्तमः कार्तिकेयः स्यात्, कुमारः स्यादधाष्टकः। नवमः षण्मुखश्चैव, दशमः कुक्कुटध्वजः, एकादशः शक्तिधरो, गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी, षाण्मातुरचतुर्दशः, क्रौञ्चभित् पञ्चदशकः, षोडशः शिखिवाहनः। एतत् षोडशनामानि जपेत् सम्यक् सदादरम्। विवाहे दुर्गमे मार्गे, दुर्जये च तथैव च। कवित्वे च महाशस्त्रे, विज्ञानार्थी फलं लभेत्। कन्यार्थी लभतेत् कन्या, जयार्थी लभते जयम्। पुत्रार्थी पुत्रलाभश्च, धनार्थी लभते धनम्। आयुरारोग्यवस्यश्च, धनधान्यसुखावहम्। सुब्रह्मण्यं प्रणम्यहं, सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा, द्वितीयो स्कन्द एव च, अग्निभूश्च तृतीयः स्यात्, बाहुळेयश्चतुर्थकः। गाङ्गेयः पञ्चमो विद्यात्, षष्ठः शरवणोद्भवः, सप्तमः कार्तिकेयः स्यात्, कुमारः स्यादधाष्टकः। नवमः षण्मुखश्चैव, दशमः कुक्कुटध्वजः, एकादशः शक्तिधरो, गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी, षाण्मातुरचतुर्दशः, क्रौञ्चभित् पञ्चदशकः, षोडशः शिखिवाहनः। एतत् षोडशनामानि जपेत् सम्यक् सदादरम्। विवाहे दुर्गमे मार्गे, दुर्जये च तथैव च। कवित्वे च महाशस्त्रे, विज्ञानार्थी फलं लभेत्। कन्यार्थी लभतेत् कन्या, जयार्थी लभते जयम्। पुत्रार्थी पुत्रलाभश्च, धनार्थी लभते धनम्। आयुरारोग्यवस्यश्च, धनधान्यसुखावहम्। सुब्रह्मण्यं प्रणम्यहं, सर्वज्ञं सर्वगं सदा अभीप्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा, द्वितीयो स्कन्द एव च, अग्निभूश्च तृतीयः स्यात्, बाहुळेयश्चतुर्थकः। गाङ्गेयः पञ्चमो विद्यात्, षष्ठः शरवणोद्भवः, सप्तमः कार्तिकेयः स्यात्, कुमारः स्यादधाष्टकः। नवमः षण्मुखश्चैव, दशमः कुक्कुटध्वजः, एकादशः शक्तिधरो, गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी,
षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम्।